सप्तषष्टितमः सर्गः सीतावचनानुवादः। एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेधयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभा पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा ततं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विररादस्तनान्तरे पर्यायेण च सुप्तस्त्वं देव्यङ्के भरताग्रज पुनश्च किल पक्षी स देव्या जनयति व्यथां पुनः पुनरुपागम्य विररादभृशं किल ततस्त्वं बोधितस्तस्याः शोणितेन समुक्षितः वायसेन च तेनैव सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्ता परन्तप तां तु दृष्ट्वा महाबाहो दारितां च स्तनान्तरे आशीविष इव क्रुद्धो निःश्वसन्नभ्यभाषथाः नकाग्रैकेन ते भीरु दारितं तु स्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समवैक्षताः नकैः सरुधिरैस्तीक्ष्णैस्तामेवाभिमुखं स्थितं सुत किल स शक्रस्य वायसः पततां वरः धरान्तरचरः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं कृथा क्रूरां मतिमतां वर सदर्भं संस्तरात् गृह्य ब्रह्मास्त्रेण ह्ययोजयः सदीप्त इव कालाग्निर्ज्वालाभिमुखः खगं क्षिप्तवांस्त्वं प्रदीप्तं हि दर्भं तं वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः स पित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरेवागतस्त्रस्तत्त्वत्सकाशमरिन्दम स तं निपतितं भूमौ शरण्यः शरणागतं वदारमपि काकुत्स्थ कृपया पर्यपालयः भोगमस्त्रं न शक्यं तु कर्तुम् इत्येव राघव भवांस्तस्याक्षि काकस्य हिनस्ति स्म स दक्षिणं राम त्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववान् शीलवानपि किमर्थम् अस्त्रं रक्षसु न योजयति राघवः न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रति समासितुं तस्य वीर्यवतः कच्चिद् यद्यस्ति मयि सम्भ्रमः क्षिप्रं सुनिश्चितैर्बाणैर्हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन् महदस्ति न संशयः समर्थौ सहितौ यन्मां नावेक्षेते परन्तपौ वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितं पुनरप्यहमार्यां तामिदं वचनम् अब्रवम् त्वच्छोकविमुखो रामो देवी सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि भामिनी तावुभौ नरशार्दूलौ राजपुत्रावनिन्दितौ तद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वां वरारोहे त्वां पुरीं नयते ध्रुवम् यत्तु रामो विजानीयात् अभिज्ञानम् अनिन्दिते प्रीतिसञ्जननं तस्य प्रदातुं त्वमिहार्हसि साभिवीक्ष्य दिशः सर्वा वेण्युद्ग्रन्थनमुत्तमं मुक्त्वा वस्त्राद्ददौ मह्यं मणिमेतं महाबल
प्रतिगृह्य मणिं दिव्यं तव हेतोरभूद्वः शिरसा ताम्रणं यार्याम् अहमागमने त्वरे गमने च कृतोत्साहमवेक्ष्य वरवर्णिनि विवर्धमानं च हीमाम् उवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पसन्दिग्धभाषिणि नमोत्पतनसम्भ्रान्ता शोकवेगसमाहता हनुमन्सिंहसङ्काशौ तावुभौ रामलक्ष्मणौ सुग्रीवश्च महामात्यं सर्वान् ब्रूयाह्यनामयम् मामुवाच ततः सीता सभाग्योऽसि महाकवे यथा च सा महाबाहुर्मां तारयति राघवः अस्मादुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभत्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते यद्वास्तु हरिप्रवीर एतत्तवार्यान्द्रपराजसिंह सीतावच प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धस्व सीतां कुशलां समग्राम् इति श्रीमद् रामायणे सुन्दरकाण्डे सप्तषष्टितमः सर्गः।